अभिवादये अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। पश्चिमबंगाल तमिलनाडु राज्ययोः निर्वाचन प्रचाराभियानं तीव्रीभूतम्। भाजपायेतेतस्य दलस्य वरिष्ठः नेता अमितशाहः पश्चिमबंगाल राज्ये दलसम्बद्धं संकल्पपत्रं प्रवर्तयेत्। जनसभायाः मार्गीय प्रदर्शनस्य अपि कार्यक्रमाः तदीयाः तत्र। नीतीशकुमारः अद्य राज्यसभायाः सदस्यत्वेन स्वीकुर्यात् शपथवचनम्। बिहारस्य नवीनमुख्यमन्त्रिविषये अद्य नवदिल्ल्याम् अनुष्ठिता भवेत् चर्चा। नवमं हिन्दमहासागरसम्मेलनं मॉरिशस देशे अद्य प्रभृति आरभेत। विदेशमन्त्री डॉक्टर एस जयशंकर इत्यसौ भारतपक्षतः भवेत् सम्मिलितः। एतन्मध्ये तेन मॉरिशस देशस्य प्रधानमन्त्रिणा नवीन रामगुलाम इत्येतेन सह द्विपक्षस्तरीयसम्बन्धान् समालक्ष्य विहिता विशिष्टचर्चा। पुतिन इत्येतेन ऑर्थोडॉक्स ईस्टर इत्येतदालक्ष्य यूक्रेन देशेन सह 32 होरावधिकस्य संघर्षविरामस्य समुद्घोषणा विहिता। रशिया देशस्य सेना आक्रमणानि अवरोद्धुं तेन प्रत्यादिष्टा। लेबनन देशेन साक्षात् आरभेत वार्ताः इस्राएल देशः। संयुक्त राज्य अमेरिका ईरान इत्येतयोः देशयोः मध्ये अपि शान्तिवार्ता समारम्भः अद्य प्रभृति। उपराष्ट्रपतिः जेडी वेन्स इत्यसौ संयुक्त राज्य अमेरिका देशस्य कुर्यात् नेतृत्वम्। अथ एशियावर्ति मुष्टि प्रतियोगितायां भारतीय महिलानाम् ऐतिहासिकं प्रदर्शनम्। भारतीय महिलादलेन अत्र 4 स्वर्णपदकानि समेत्य 10 पदकानि विजित्य प्रतियोगितायां समर्जितं शीर्षस्थानम्। साम्प्रतं वार्ताः विस्तृतीकृताः। पश्चिमबंगाल तमिलनाडु राज्ययोः समस्तैः दलैः सर्वशक्त्या निर्वाचनप्रचाराभियानं विधीयमानमस्ति। नेतारः सततं निर्वाचनजनसभाः कुर्वन्ति। एतस्मिन् क्रमे केन्द्रीय गृहमन्त्री अमितशाहः पश्चिमबंगालराज्यस्य यात्रां कुर्यात्, यत्र असौ भाजपा इत्येतस्य दलस्य संकल्पपत्रमपि प्रवर्तयेत्। अपराह्णे अमितशाहः पश्चिम मेदिनीपुर जनपदस्य डेवरा विधानसभायां जनसभाम् अपि सम्बोधयेत्। अथ सायंकाले खड्गपुरे मार्गीय प्रदर्शनं कुर्यात्। अवधेयास्पदमस्ति यत् खड्गपुर सदर आसन्द इत्याख्ये निर्वाचनरणे असौ भाजपा इत्येतस्य दलस्य तावत् प्रत्याशिनः दिलीप घोषस्य समर्थने जनसभां कुर्यात्। असम केरलम इत्येतयोः राज्ययोः अथ पुदुचेरी प्रदेशे च विधानसभागत निर्वाचनानुगुणम् एकचरणवर्ति एव मतदानं ह्यः सम्पन्नम् अभवत्। आहत्य 96,200 विधानसभासनार्थं ह्यः सकलमपि मतदानं जातम्। एतेषु विधानसभागतेषु आसनेषु असमराज्यस्य 26,100 आसनानि, केरलमित्याख्यस्य राज्यस्य 40,100 आसनानि, अथ पुदुचेरी प्रदेशस्य च 30 आसनानि सन्ति। तावत् असमराज्ये प्रतिशतं 85तः अपि अधिकमानं यावत्, केरलमित्यत्र प्रतिशतं 78तः अधिकमानं यावत्, अथ च पुदुचेरी प्रदेशे अपि प्रतिशतं प्रायः 90 यावत् मतदानम् अंकितं जातम्। वस्तुतः समग्रे अपि मतदानक्रमे मतदातृषु विशेषोत्साहः दृष्टिं गतः। अवधेयास्पदमस्ति यत् एतेषु प्रदेशेषु प्रायः 10 लक्षतः अपि अधिकसंख्याकाः मतदातारः प्रथमवारं मतदानप्रयोगार्थम् अर्हाः ख्यापिताः सन्ति। अन्यत् तथ्यान्तरादीनि यदि वीक्षामहे तर्हि अवधेयास्पदमस्ति यत् असमराज्यस्य 26,100 आसनेषु 41 संख्याकानां राजनीतिकदलानां 22,700 संख्याकाः प्रत्याशिनः निर्वाचनसङ्गरे सन्ति। अपरत्र केरलम् इत्यत्र प्रायः 5.3 कोटि संख्याकाः मतदातारः 10,900 संख्याकानां प्रत्याशिनां राजनीतिकभाग्यनिर्धारणं मतदानपेटिकायां विहितवन्तः। एवमेव पुदुचेरी प्रदेशसम्बद्धेषु विधानसभागत निर्वाचनपरेषु 30 संख्याकेषु आसनेषु 20 संख्याकानां राजनीतिकदलानां 94,200 संख्याकाः प्रत्याशिनः निर्वाचनसङ्गरे मतदानात् परं साम्प्रतं मतगणनादिनं प्रतीक्षमाणाः।
असमराज्ये तावत् निर्वाचनपरः मतदानक्रमः ह्यस्तनः विशेषोत्साहसंयुतः दृष्टिं गतः। मतदानकेन्द्रेषु मतदातृसमूहानां दीर्घाः शृङ्खलाः सर्वैः अक्षिसात् कृताः, यत्र वयोवृद्धानां, महिलानां किं वा रोगाक्रान्तानाम् अपि जनानां परं विशेषोत्साहिजनानां महती संख्या मतदानोत्साहक्रमं सर्वथा अन्वर्थयन्ती लक्षिता अभवत्। असम राज्यस्य मुख्यमंत्री जालुकाबारी विधानसभा क्षेत्रीयः च प्रत्याशी डॉक्टर हेमंत बिस्वा शर्मा इत्यसौ ह्यः स्वमतदानक्षेत्रीये केन्द्रे स्वमतप्रयोगं विहितवान्। तदवसरे तदीयाः परिवारजनाः अपि मतदानप्रयोगरताः दृष्टिं गताः। असम राज्यस्य मुख्यमन्त्रिणा तावत् मतदानगतं जनोत्साहम् अभिलक्ष्य निरूपितं यत् जनता विहितं मतदानं वस्तुतः राज्यविकासोद्देश्यसह कृतम् इति सर्वैः अनुभवितुं शक्यम्। निर्वाचनानुगुणं मतदानमालक्ष्य सज्जे पश्चिमबंगालराज्ये तावत् पुनरपि हिंसाभयमयं गम्भीरं वातावरणम् अनुभूयमानमस्ति। नन्दीग्राम पानीहाटी इत्येतयोः क्षेत्रयोः घटनाद्वयेन राज्यस्य सुरक्षाविधिव्यवस्थादिविषयान् आश्रित्य गम्भीरप्रश्नाः पुनरपि समक्षम् उद्भूताः सन्ति। तावत् महिलाः विरुध्य हिंसा राजनीतिकदुर्व्यवहारारोपपरैः प्रकरणैः निर्वाचनायोगः तावत् विशिष्य सक्रियः दृष्टिं गतः अस्ति। प्रधानमन्त्रिणा नरेन्द्र मोदिना ह्यः पश्चिमबंगालराज्ये निर्वाचनप्रचारपराः 3 जनसभाः सम्बोधिताः। तत्र आसनसोलनगरे तावत् प्रधानमन्त्रिणा उक्तं यत् सम्पूर्णे पश्चिमबंगालराज्ये कृष्णाङ्गारसिकताद्रव्ययोः आततायिनाम् आतङ्कमात्रं प्रसृतमस्ति। तेन सहैव उक्तं यत् लेफ्ट, कांग्रेस, टीएमसी इत्येतानि सर्वाणि अपि दलानि पश्चिमबंगालराज्यं केवलं विनाशोपहारमेव प्रायच्छन्। सहैव प्रधानमन्त्री निरूपितवान् यत् भाजपा इत्येतद्दलं नूनं पश्चिमबंगालराज्यं सुशासनदृष्ट्या पुनः संघटयितुं तत्परमस्ति इति। बीते कई दशकों में बंगाल ने हर पार्टी पर विश्वास करके देखा। पहले कांग्रेस, फिर लेफ्ट, फिर टीएमसी, लेकिन ये सब के सब एक ही चट्टे बट्टे के कट्टे हैं। लेकिन सबने एक ही काम किया, बंगाल के लोगों को धोखा दिया। बंगाल के लोगों के सपनों को मिट्टी में मिला दिया। बंगाल के लोगों के भविष्य को कुचल दिया। तावत् प्रधानमन्त्रिणा उक्तं यत् पश्चिमबंगालराज्यस्य महिलाः सम्मानं, सुरक्षाम् अथ च समृद्धिमिच्छन्ति, किन्तु पश्चिमबंगालराज्यस्य निर्मम प्रशासनम् एवं विधां सुस्थितिं प्रकल्पयितुं न केवलम् असफलम् अभवत्, प्रत्युत अत्रत्यं निर्मम राज्यप्रशासनं तु सर्वथा विपरीतमाचरति अथ बलात्कारिणां पक्षे एव तिष्ठति इति सप्रमाणं सिद्धं जायते। प्रधानमन्त्रिणा देशे विशेषतः एतस्मिन् राज्ये अवैधप्रवेशकानां समस्यापरः विषयः उत्थापितः। तेन इह उक्तं यत् तुष्टीकरणाधृतां राजनीतिं कुर्वती टीएमसी इत्येतत् राज्यप्रशासनम् आहत्य राज्यस्य एतस्य सांस्कृतिकपरिचयनाशाय एव उद्यतमस्ति इति। प्रधानमंत्री नरेन्द्र मोदी सद्य एव दृश्यांकन विशेषे विशिष्टं सन्देशं प्रयच्छन् अलक्षितः। वस्तुतः दृश्यांकन विशेषे एतस्मिन् देशे राजनीतिक्षेत्रे महिलोपस्थितिपरम् आरक्षणं प्रतिशतं 63 यावत् अचिरात् परिपालितं जायेत इत्येतस्मिन् विषये प्रधानमन्त्रिणा स्वकीयाः विचाराः प्रस्तुताः। प्रधानमन्त्र्यनुसारेण विकसित भारतरूपं लक्ष्यम् अवाप्तुं नारीशक्तेः पूर्णसामर्थ्यस्य समुपयोगः नितान्तम् आवश्यकः। असौ तावदत्र विशिष्य सन्दिष्टवान् यत् अग्रिमलोकसभा निर्वाचनक्रमे राजनीतिक्षेत्रे आरक्षणसाहाय्य समन्वितानां हि महिलानां समुपस्थितिः प्रतिशतं 63 भवेत् इति निध्याय एतस्यैव मासस्य 16 दिनाङ्कतः 18 दिनाङ्कं यावत् संसदः विशेषसत्रस्य अनुष्ठानं भवेत्। भारतीय प्रशासनेन सूचितं यत् पश्चिम एशियावर्तिनां येषां देशानां वायव्यक्षेत्रम् उद्घाटितमस्ति तेभ्यः देशेभ्यः भारतं प्रति विमानयानानि निरन्तरं प्रचलन्ति। एतस्मिन् वर्षे फेब्रुवरी मासस्य 28 दिनाङ्कात् आरभ्य पश्चिम एशियावर्ति देशेभ्यः 15,000,000-तः अधिकसंख्याकाः यात्रिणः भारतस्य यात्रां विहितवन्तः। विदेशमन्त्रालयस्य खातिक्षेत्रवीक्षकः अपरसचिवः असीम आर महाजन इत्यसौ सूचितवान् यत् ईरान देशात् भारतीयनागरिकाणां सुरक्षितनिष्कासनार्थं प्रशासनं निरन्तरं कार्यं सम्पादयदस्ति इति।
भारतीयध्वजयुक्तं ग्रीन आशा इति तैलवाहनं 415 टन परिमितं LPG इति वातीन्धनमादाय भारतं प्राप्तम्। यदि होर्मुज् सामुद्रिक सन्धिमार्गं पारं प्रकृत्य ह्यः एव नवमुम्बईनगरस्य JNP पोतस्थले तत्र आगतम्। अतः पूर्वं ग्रीन सान्वी भारतीयं तैलवाहनम् अपि होर्मुज् सामुद्रिक सन्धिमार्गम् उल्लङ्घ्य प्रचलति। तावत् केन्द्रप्रशासनेन उक्तं यत् देशे LPG इत्येतस्य वातीन्धनस्य आपूर्तिः सामान्या नियन्त्रणे च अस्ति। पेट्रोलियम इति मन्त्रालयेन राज्येभ्यः केन्द्रशासितप्रदेशेभ्यः च 5 किलोग्राम भारयुतस्य LPG इत्येतद् वातीन्धनकोशस्य आपूर्तिं द्विगुणितां विधातुं निर्देशः दत्तः। एतेन प्रवासी श्रमिकेभ्यः वातीन्धनं सुलभं भवेत्। मन्त्रालयस्य सचिवः पंकज मित्तल इत्यसौ अवदत् यत् अतिरिक्तवातीन्धनकोशाः विशेषतया प्रवासी श्रमिकेभ्यः वितरिताः भवेयुः। एतस्मिन् तैलविपणन निर्माण्यः च साहाय्यं कुर्युः। नीतीशकुमारः अद्य राज्यसभायाः सदस्यत्वेन शपथवचनं स्वीकुर्यात्। तावत् बिहारस्य नवीनमुख्यमन्त्रिविषये नवदिल्ल्याम् अद्य एव विशिष्टा चर्चा अपि अनुष्ठिता स्यात् इति सप्रमाणम् आकल्यमानम्। नवमं हिन्दमहासागरसम्मेलनं मॉरिशसदेशे अद्य प्रभृति आरभेत। विदेशमन्त्री डॉक्टर एस जयशंकर इत्यसौ भारतपक्षतः अत्र विशिष्य सम्मिलितः भवेत्। एतन्मध्ये तावत् तेन मॉरिशसदेशस्य प्रधानमन्त्रिणा नवीन रामगुलाम इत्येतेन सह द्विपक्षस्तरीयसम्बन्धान् समालक्ष्य विशिष्टा चर्चा अपि विहिता। व्लादिमिर पुतिन इत्येतेन ऑर्थोडॉक्स ईस्टर इत्येतदालक्ष्य यूक्रेन देशेन सह 32 होरावधिकस्य संघर्षविरामस्य समुद्घोषणा अचिरादेव विहिता अस्ति। रशिया देशस्य सेना तावत् तेन आक्रमणानि अवरोद्धुं सर्वतः प्रत्यादिष्टा। लेबनन देशेन साक्षात् आरभेत इस्राएल देशः वार्ताः। संयुक्त राज्य अमेरिका ईरान इत्येतयोः देशयोः मध्ये अपि शान्तिवार्ता समारम्भः अद्य प्रभृति एव जायते। उपराष्ट्रपतिः JD Vance इत्यसौ संयुक्त राज्य अमेरिका देशस्य तावत् नेतृत्वम् अत्र कुर्यात्। वर्ल्ड बैंक इत्येतेन नाम विश्वधनकोशेन प्रवर्तमान वित्तवर्षार्थं भारतस्य आर्थिकवृद्धेः पूर्वानुमानं प्रतिशतं 6.6 यावत् प्रकटितमस्ति। एतत् पक्षतः निरूपितं जातं यत् पश्चिमेशिया सङ्कटात् उत्पन्नानि समाह्वानानि नूनं विकासगतिं प्रभावयितुं शक्नुवन्ति इति। यद्यपि वस्तुसेवाकरप्रतिशतमितिषु अपचित्य प्रारम्भिकमासेषु उपभोक्तॄणाम् आवश्यकयाचनाभ्यः सहयोगः अपि लभ्येत इति अवबोध्यं तथ्यम्। बुधवासरे प्रकाशिते दक्षिण एशिया आर्थिकाद्यतन प्रतिवेदने निरूपितं यत् भारतस्य विकासप्रतिशतमितिः गतवित्तीयवर्षस्य 7.1 मितेः संवर्ध्य एतद्वित्तीयवर्षे प्रतिशतं 7.6 यावत् स्यादिति अनुमितमासीत्। परम् अधुना तदनुमानं संशोध्य प्रतिशतं 6.6 यावत् स्थिरीकृतमस्ति इति विशेषः। एशियावर्ति मुष्टिप्रतियोगितायां भारतीयमहिलानाम् ऐतिहासिकं प्रदर्शनं सर्वैः अक्षिसात् कृतमस्ति। तावदत्र भारतीयमहिलादलेन 4 स्वर्णपदकानि समेत्य 10 पदकानि विजित्य प्रतियोगितायां शीर्षस्थानं समर्जितमस्ति। एतेन सह एव वार्तासंस्करणमेतत् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।